सप्त श्लोकी गीता ओमित्येकाक्षरम् ब्रह्मा व्याहरन्मामनुस्मरन् यः प्रयाति त्यजन् देहम् स याति परमाम् गतिम् स्थाने ऋषिके श प्रकीर्त्या जगत्प्रहर्षत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादम् तत्सर्वतोखिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविम् पुराण मनुषासितार मणोरणीयां समनुस्मरेद्यः सर्वस्य धाता रमचिन्त्यरूप मादित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाख मह्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेदसवेदवित् सर्वस्य चाहम् हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वे दविदेव चाहम् मद्भक्तो भवमद्भक्तो मद्याजीमाम् नमस्कुरु वैश्यसि युक्त्वैव मात्मानं मत्परायणः